चतुर्थः सर्गः लङ्कापुरी प्रवेशः। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनूमान् कपिसत्तमः। अद्वारेण महाबाहुः प्राकारमभिपुप्लुवे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः। प्रविश्य नगरीं लङ्कां कपिराजहितं करः चक्रेथ पादं सव्यं च शत्रूणां स तु मूर्धनि। प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितं। ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः हसितोत्कृष्टनिनदैः तूर्यघोषपुरःसरैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमुख्यैः पुरी रम्या बभासेद्यौरिवाम्बुदैः। प्रजज्वाल तदा लङ्का रक्षो गणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता। तां चित्रमाल्याभरणां कपिराजहितं करः राघवार्थं चरन् श्रीमान् ददर्श च ननन्द च। भवनाद्भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः। शुश्राव मधुरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदसमृद्धानां दिवि चाप्सरसामिव। शुश्राव काञ्चीनिनदं नूपुराणां च निस्वनं सोपाननिनदांश्चैव भवनेषु महात्मनाम् आस्फोटितनिनादांश्च क्ष्वेलितांश्च ततस्ततः। शुश्राव जपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातु दानान् ददर्शसः। रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो बलं महत्। ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः। दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा। धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान्। नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान्न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः। पताकाध्वजिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः। स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेषसमायुक्तान् यथास्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रम् आरक्षं मध्यमं कपिः। रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तःपुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितम् पुण्डरीकावतंसाभिः परिखाभिः समावृतम् प्राकारावृतमत्यन्तम् ददर्श स महाकपिः। त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं वाजिहेषितसङ्घुष्टं नादितं भूषणैस्तथा
रथैर्यानैर्विमानैश्च तथा गजहयैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितम् रुचिरद्वारम् मत्तैश्च मृगपक्षिभिः रक्षितम् सुमहावीर्यैः यातुधानैः सहस्रशः राक्षसाधिपतेर्गुप्तम् आविवेश गृहम् कपिः सहेमजाम्बूनदचक्रवालम् महार्हमुक्तामणिभूषितान्तम् परार्धकाला गरुचन्दनाक्तम् सरावणान्तःपुरमाविवेश। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे लङ्कापुरीप्रवेशो नाम चतुर्थः सर्गः।